नमस्कारः सर्वेभ्यः। वयं जानीमः अद्यत्वे वयं स्वप्नवासव दत्तं नाटकं पठामः। अस्य नाटकस्य प्रथमे अंके इतः पूर्वं वयं पञ्च अन्वितिपर्यन्तं पठितवन्तः। तत्र क्रमशः प्रथमान्वितौ नाटकस्य स्वरूपं, लक्षणं, भेदाः, पुनः भासस्य नाट्यशैली, भासविरचितानां नाटकानां विषये सामान्य चर्चां कृतवन्तः। द्वितीयान्वितौ स्वप्नवासव दत्तं नाटकस्य आरम्भः कथं भवति, नान्दी किं भवति, पुनः सूत्रधारः किं भवति इत्यादिकं नाटकस्य आरम्भविषये चर्चां कृतवन्तः। द्वितीयान्वितौ पुनः रङ्गभूमौ पद्मावत्याः प्रवेशः, यौगन्धरायणस्य परिव्राजकरूपेण प्रवेशः, पुनः वासवदत्तायाः अवन्तिकारूपेण प्रवेशः भवति, तस्मिन् विषये अस्माभिः पठितम्। तृतीयान्वितौ तस्याः पद्मावत्याः धर्माचरणस्य विषये पठितवन्तः। चतुर्थान्वितौ न्यासरूपेण अवन्तिकायाः संरक्षणं पद्मावती स्वीकरोति तथा यौगन्धरायणः तद् निवेदनं करोति इत्यादिकं चर्चां वयं पठितवन्तः। पञ्चमान्वितौ लावणकग्रामस्य ब्रह्मचारी आगच्छति, सः उदयनस्य इतिवृत्तं श्रावयति, तावत् परिमितं वयम् अधुना पठितवन्तः। तत्र सः विज्ञापयति यत् उदयनस्य अधुना तादृशी स्थितिः वर्तते यादृशी स्थितिः वस्तुतः चक्रवाकपक्षिणः अपि न भवति, तथा च विरहोत्कण्ठितानाम् अन्येषां स्त्रीयुक्तजनानाम् अथवा स्त्रीभिः वियुक्तानां जनानाम् अपि स्त्री एतादृशी स्थितिः न भवति यथा अधुना उदयनस्य स्थितिः वर्तते। तस्मिन्नेव सन्दर्भे अधुना राज्ञः उदयनस्य विलापवर्णनम् इति शीर्षकम् आधारीकृत्य षष्ठान्वितिं प्रति प्रविशामः। अस्य कालांशस्य पाठनीयाः विषयाः भवन्ति रुमण्वान् नाम आमात्यस्य चरित्रवर्णनं, राज्ञः उदयनस्य विलापवर्णनं, न्यासरक्षणार्थं विनिवेद्य यौगन्धरायणस्य प्रस्थानम्। वस्तुतः काञ्चुकीयः वदति यत् न्यासस्य रक्षणं अतीव दुष्करं कार्यं वर्तते, किन्तु पद्मावती न्यासरूपेण अवन्तिकायाः रक्षणार्थम् आत्मनः अभिमतिं ददाति। तदा सः यौगन्धरायणः न्यासरूपेण अवन्तिकां संस्थाप्य प्रस्थानं करोति इत्यस्मिन् सन्दर्भे अत्र पठिष्यामः। पुनः तपोवनात् पद्मावत्याः प्रस्थानं, तदनन्तरम् उपसंहारः इति अस्मिन् कालांशे एतेषु पाठ्यबिन्दुषु प्रथमं बिन्दुम् आधारीकृत्य अधुना चर्चां कुर्मः। रुमण्वान् नामामात्यस्य चरित्रवर्णनम् इति शीर्षकं वर्तते। अधुना यौगन्धरायणः वदति अथ भोः तं तु पर्यवस्थापयितुं न कश्चिद्यत्नवान् आमात्यः, अर्थात् कश्चन आमात्यः तस्य उदयनस्य रक्षणार्थं प्रयासं न कृतवान् इति पृच्छति यौगन्धरायणः। तदा सः किं वदति ब्रह्मचारी, सः वदतु अस्ति रुमण्यमान्नामात्यो दृढं प्रयत्नवांस्तत्र भवन्तं पर्यवस्थापयितुम्, अर्थात् सः ब्रह्मचारी वदति रुमण्यमान् नाम आमात्यः कश्चन वर्तते, सः अतीव दृढतया उदयनस्य रक्षणार्थं यतते, तं संस्थापयितुं प्रयत्नं करोति अयं रुमण्यमान् नाम आमात्यः। रुमण्यमान् नाम यस्य वर्तते तादृशः कश्चन मन्त्रिः वर्तते यः अधुना राज्ञः उदयनस्य रक्षणार्थं पुनः स्थापनार्थं प्रयासं करोति इति ब्रह्मचारी यौगन्धरायणं प्रति वदति, सूचयति।
सहि वदति अधुना ब्रह्मचारी यत् कीदृशी स्थितिः वर्तते रुमण्यमान आमात्यस्य अनाहारे तुल्यः प्रततरुदितक्षामवदनः शरीरे संस्कारं नृपति समदुःखं परिवहन् दिवा वा रात्रौ वा परिचरति यत्नैर्नरपतिं नृपः प्राणान् सद्यस्त्यजति यदि तस्याप्यु परमः। अर्थात् यदि अयम् आमात्यः वर्तते यः सः यदि राजा शरीरमपि त्यजति तदा सोऽपि शरीरं त्यक्तुं समर्थः वर्तते। तदेव अस्मिन् पद्ये उक्तं वर्तते, अस्य अन्वयः वर्तते अनाहारे तुल्यः प्रततरुदितक्षामवदनः नृपति समदुःखं शरीरं संस्कारं परिवहन् दिवा वा रात्रौ वा यत्नैः नरपतिं परिचरति यदि नृपः प्राणान् त्यजति तदा तस्य अपि सद्यः उपरमः। अर्थात् अनाहारे तुल्यः वर्तते, अनाहारे राजा तस्याः वासवदत्तायाः वियोगे भोजनं न करोति, सोपि अनाहारं करोति। अतः अयं रुमण्यवान् नाम आमात्यः यः वर्तते, मन्त्रीः यः वर्तते, सोपि भोजनं न करोति, सोपि अनाहारः भवति, सोपि आहारेण विरहितः भवति। अतः अनाहारे उभौ अपि तुल्यौ स्तः, राजा अपि अनाहारं करोति, अयम् आमात्यः अपि अनाहारं करोति। पुनः प्रततरुदित क्षामवदन, सः प्रतिनित्यं रुदति, तेन अतीव कृशकाय सञ्जातः, तदा अयं रुमण्यवान् अपि तद्विषये चिन्तां कृत्वा सोऽपि अतीव कृशकाय सञ्जातः। नृपति समदुःखं शरीरं शरीरे संस्कारं परिवहन् दिवा वा रात्रौ वा यत्नैः नरपतिं परिचरति। अर्थात् नृपति समम् एव सुखं दुःखं च परिसहन्, सः सहनं कृत्वा सुखानुभूतिं कृत्वा दुःखानुभूतिं कृत्वा सोऽपि दिवा स्यात् अथवा रात्रौ स्यात् बहु यत्नैः नरपतेः अनुकरणम् अनुचरणम् अनुसरणं करोति। अर्थात् नृपतिः यदा यथा करोति तथा सोऽपि करोति, तेनैव सः आत्मसात् रूपेण सः आत्मसात् करोति, तेनैव सः संश्लिष्टः तिष्ठति इति। यदि नृपः प्राणान् त्यजति, कदाचित् नृपः प्राणान् अपि त्यजति, नृपः राज्ञः मृत्युरपि भवति, तदा तस्य अपि सद्यः उपरमः, तर्हि आमात्यस्यापि सद्यः एव मृत्युः भविष्यत्येव। एतादृशी स्थितिः वर्तते अधुना रुमण्यमानाम् आमात्यस्य तथा उदयनस्य। एतादृशी अतीव दुःखपूर्णा स्थितिः वर्तते उदयनस्य इति बोधयति ज्ञापयति ब्रह्मचारी। तर्हि वासवदत्त अधुना स्वगतं, मनसि किं विचारयसि? दिष्ट्या सुनिक्षिप्त इदानीम् आर्यपुत्रः, अर्थात् सौभाग्यवशात् अधुना अयम् आर्यपुत्रः श्रेष्ठपुत्रः यः राजा उदयनः वर्तते सः सुष्ठु हस्ते गतवान्। यः सुयोग्यः तस्य आमात्यः वर्तते, तस्य संरक्षणे अधुना सौभाग्यवशादेव अयं राजा उदयनः वर्तते। तदेव वदति दिष्ट्या सुनिक्षिप्त इदानीम् आर्यपुत्रः, सौभाग्यवशात् सुष्ठु हस्ते सः अस्ति। पुनः यौगन्धरायणः अपि आत्मगतं मनसि विचारयति, किं विचारयति? अहो किमस्ति, रुमण्यवान् अतीव महतरं भारं वहति, भारं सः अधुना वहति रुमण्यवान्। अयं तु भारात् ततः समागत भारं त्यक्त्वा आगतवान्, किन्तु रुमण्यवान् अधुना महत् भारं वहति, महत् भारम् उत्थापयति। कुतः उत्थापयति, कथं, केन कारणेन इति वदति अस्ति अत्र। सविश्रमो हि अम्भारः प्रसक्तस्तस्य तुश्रमः तस्मिन् सर्वमधीनं हि यत्राधीनो नराधिपः। अर्थात् सविश्रमो ह्यं भारः प्रसक्तस्य तु श्रमः, सविश्रमो हि अयं भारः, मम भारः तु अपगतः, पुनः तस्य भारः प्रसक्तः, इतोपि दृढः सञ्जातः। तदेव अन्वये वदति हि अयं भारः सविश्रमः, तस्य तु श्रमः प्रसक्तः, हि
तस्मिन् सर्वम् अधीनम् यत्र नराधिपः अधीनः, अर्थात् मम भारः तु अपगतः, अहं राज्यं त्यक्त्वा अत्र आगतवान्, किन्तु रुमण्यवान् तु तत्रैव वर्तते, तर्हि मत् यत् करणीयम् आसीत् कार्यं तदपि अधुना सः रुमण्यवान् एव आचरति करोति, तर्हि तस्य उपरि तु इतोपि भारः आपतितः, महान् भारः आपतितः, तदेव अयं भारः सविश्रमः, अहं तु भारं त्यक्त्वा आगतवान्, तस्य तु श्रमः प्रसक्तः, तस्य तु भारः इतोपि वर्धितः, यतोहि सर्वं तस्मिन् सर्वम् अधीनं यत्र नराधिपः अधीनः, नराधिपः यत् किमपि कुर्यात् सम्यक् कुर्यात् सम्पूर्णं तद् अधुना रुमण्यवान् तस्यैव अधीनं वर्तते, स एव राज्यस्य पुनः राज्ञः रक्षणं सम्यक्तया कर्तुं शक्नोति, अत एव तस्य भारः इतोपि वर्धितः इति वदति यौगन्धरायण, मनसि विचारयति, सर्वेषां पुरतः नोत्थापयति, आत्मगतं वर्तते एतत्। पुनः राज्ञः उदयनस्य विलापवर्णनं करोति, कः यौगन्धरायणः, प्रकाश सर्वेषां पुरतः, अथ भोः पर्यवस्थापित इदानीं स राजा, अधुना राज्ञः का स्थितिः वर्तते इति यौगन्धरायणः वदति, तदा ब्रह्मचारी वदति तदिदानीं न जाने, अर्थात् अधुना का स्थितिः वर्तते राज्ञस्य तत्तु इदानीम् अहं न जानामि, इह तया सह हसितम्, इह तया सह कथितम्, इह तया सह पर्यसितम्, इह तया सह कुपितम्, इह तया सह शयितम् इत्येवं तं विलपन्तं राजानम् आमात्यै महता यत्नेन तस्मात् ग्रामात् गृहीत्वा अपकरान्तं ततो निष्क्रान्ते राजनी प्रोषितनक्षत्रचन्द्रमिव भो रमणीयः संवृत्तः स्वग्रामः ततो अहमपि निर्गतोऽस्मि। अर्थात् यदा यौगन्धरायणः पृच्छति यत् अधुना तस्य राज्ञः का स्थितिः वर्तते, तदा ब्रह्मचारी वदति का स्थितिः वर्तते तद् इदम् अहं न जानामि, कथं न जानामि, यत् यतोहि राजा यः आसीत् सः वारं वारं विलापं करोति स्म, इह अस्मिन् स्थाने तया सह हसितं, तया सह हासं कृतम् आसम्, हसामि स्म तया सह उपविश्य अस्मिन् स्थाने, इह तया सह कथितम्, अत्र तया सह एनां वार्ताम् उक्तवान्, अनेन प्रकारेण वार्तालापं कृतवान्, इह तया सह पर्युषितम्, अस्मिन् स्थाने तया सह निवासं कृतवान्, इह तया सह कुपितम्, अत्र केनापि कारणेन तस्याः उपरि क्रोधमपि प्रदर्शितवान्, इह तया सह सहितम्, अत्र तया सह शयनं कृतवान् इत्येवं विलपन्तं राजानं वारं वारम् एतदेव सः आलपन् आसीत्, सः वदन् आसीत् राजा, तदा तं राजानम् आमात्यैः महता यत्नेन बहुप्रयासेन तस्मात् ग्रामात् पृथक् कृतवन्तः, तस्मात् ग्रामात् बहिः आनीतवन्तः, यदा सः ग्रामात् गतवान् तदा यथा नक्षत्रं नक्षत्राणि भवन्ति किन्तु चन्द्रः न भवति तर्हि तत् तेषां प्रकाशः न दृश्यते, तथैव ग्रामस्य अधुना स्थितिः वर्तते, रमणीया नास्ति, यथा अम्बरं रमणीयं न भवति तथैव सः ग्रामः अपि रमणीयतया शून्यः एव प्रतिभाति, अतः अहमपि ततः निर्गतोऽस्मि, ततः आगतवान्, यदि ततः आगतवान् तर्हि अधुना का स्थितिः, तां स्थितिं वक्तुम् अहं न पारये न शक्नोमि ज्ञापयितुम् इति वदति ब्रह्मचारी। अधुना पुनः तापसी वदति, किं वदति, स खलु गुणवान् नाम राजा, यः आगन्तुके नाप्यनेनैवं प्रशस्यते, अर्थात् सः राजा कियत् गुणवान् वर्तते यत् यः आगन्तुकः अस्ति सोपि इत्थं सम्यक् प्रकारेण तं प्रति वदति, सः अतीव गुणवान् वर्तते। पुनः चेटी वदति, भर्तृदारिके किं नु खल्वपरा स्त्री तस्य हस्तं गमिष्यति, अर्थात् भूप्रतिपालिका अन्यया तत् महिलया अन्यया स्त्रीभिः सह अन्याभिः स्त्रीभिः सह तस्य राज्ञः विवाहः भवितुं शक्नोति किम् इति, पद्मावती आत्मगतम् अर्थात् मनसि विचारयति, मम हृदयेनैव सः मन्त्रितम्, अर्थात् मया हृदयेन तस्य अभिमन्त्रणा कृता, तेन सह विवाहः कृतः मनसा एव इति पद्मावती मनसि विचारयति। पुनः
ब्रह्मचारी वदति आपृच्छामि भवन्तीं गच्छामस्तावत्, अर्थात अभिधुना अहम पृच्छामि इतः गन्तुम् इच्छामि, आज्ञां स्वीकृत इतः गन्तुम् इच्छामि इति ब्रह्मचारी वदति। उभौ गम्यताम अर्थसिद्धये, उभौ स्तः उभौ अपि वदतः अर्थसिद्धये अर्थ प्राप्तौ स्वकीयस्य अभीष्टस्य सिद्धये इतः गम्यताम गच्छन्तु इति ब्रह्मचारीं प्रति। ब्रह्मचारी तथास्तु, यथा भवन्तः वदन्ति तथा एव भवेत् इति उक्त्वा निष्क्रान्तः, रंगभूमौ सः आसीत् अधुना ततः प्रस्थानं कृतवान् इति निष्क्रान्तः। पुनः न्यासरक्षणार्थं विनिवेद्य यौगन्धरायणस्य प्रस्थानम्। यौगन्धरायण साधु, अहमपि तत्र भवत्याभ्यनुज्ञातो गन्तुमिच्छामि, अर्थात अहमपि भवत्याः आज्ञया अधुना गन्तुम् इच्छामि इति यौगन्धरायणः वदति। काञ्चुकीः वदति तत्र भवत्याभ्यनुज्ञातो गन्तुमिच्छति किल, अर्थात काञ्चुकीः पद्मावतीं प्रति वदति भवत्याः आज्ञया अयं परिव्राजकः यः वर्तते, ब्राह्मणः वर्तते, यौगन्धरायणः परिव्राजकरूपेण तत्र वर्तते, सः भवत्याः आज्ञया गन्तुम् इच्छति, किं भवती गन्तुं दास्यति इति। पद्मावती भवति आर्यस्य भगिनी आर्येण विनोत्कण्ठिष्यते, आर्येण विना सापि उत्कण्ठिष्यते, तस्य मनः न लगिष्यति, किम् आर्यं त्यक्त्वा सा अत्र स्थास्यति अथवा सापि पलायनं कदाचित् न कुर्यात् इति मनसि विचार्य वदति पद्मावती। पुनः यौगन्धरायणः वदति साधुजन हस्तगतैषा नोत्कण्ठिष्यति काञ्चुकीयम् अवलोक्य गच्छामस्तावत्, अर्थात एषा मम भगिनी ये साधुजनाः सन्ति सिद्धाः सन्ति ये सम्यक् जनाः सन्ति सज्जनाः सन्ति तेषां हस्ते अस्ति, अतः यस्याः उत्कण्ठा न भविष्यति, पलायनं न करिष्यति। पुनः काञ्चुकीयम् अवलोक्य वदति गच्छामस्तावत्, अहं तावत् इतः चलामि इति वदति यौगन्धरायणः। पुनः काञ्चुकीयः वदति गच्छतु भवान् पुनर्दर्शनाय, अस्तु भवान् गच्छतु पुनः अत्र आगन्तव्यम् इति पुनर्दर्शनाय गच्छति। यौगन्धरायणः वदति तथास्तु, यथा भवन्तः कथयन्ति तथैव भवेत् इति। इति उक्त्वा सोऽपि अधुना रङ्गमञ्चे आसीत् ततः निष्क्रान्तः ततः गच्छति। पुनः काञ्चुकीयः वदति समय इदानीम् आभ्यन्तरं प्रवेष्टुम्, अर्थात् पद्मावतीं प्रति वदति इदानीं भवती अपि गच्छतु स्वकीयं राजगृहं प्रति इति। पुनः वदति अत्र चेटी आर्ये वन्दे, प्रणामं करोमि वन्दनां करोमि। तापसी वदति जाते तव सदृशं भर्तारं लभस्व, तापसी आशीर्वादं ददाति, किं तव सदृशं भर्तारं लभस्व, यथा त्वम् असि तथैव गुणवान् चरित्रवान् भवत्याः पतिः अपि भवेत् इति आशीर्वचांसि ददाति तापसी। पुनः वासवदत्ता वदति आर्ये वन्दे तावदहम्, अहमपि वन्दनां करोमि इति वासवदत्ता अपि वदति। वासवदत्ता अत्र अवन्तिकारूपधारिणी वर्तते। तापसी पुनः तामपि वदति त्वमप्यचिरेण भर्तारं समासादय, अर्थात् त्वमपि अचिरादेव स्वस्य भर्तारस्य प्राप्तिं कुरु, तव पतिः अपि शीघ्रमेव आगच्छेत् इति वदति तापसी। पुनः वासवदत्ता वदति अनुगृहीतोऽस्मि, भवताम् आशीर्वादेन अहम् अनुग्रहिता अस्मि। पुनः तपोवनात् पद्मावत्याः प्रस्थानं भवति, काञ्चुकीयः वदति तदागम्यताम् इत इतो भवति सम्प्रतिः, कथं वदति यत् सम्प्रति खगावाशोपेतः सलिलमवगाढो मुनिजनः प्रदीप्तोऽग्निर्भाति प्रविचरति धूमो मुनिवनं परिभ्रष्टो दूराद् द्रविरपि च संक्षिप्त किरणो रथं व्यावर्त्यासौ प्रविशति सनैरस्त शिखरम्। अतीव सुन्दरं वत्सान्ध्यकालीनं वर्णनम् अत्र करोति भाषकः काञ्चुकीय मुखात्। अस्य अन्वयः वर्तते खगाः वासोपेताः मुनिजनः सलिलम् अवगाढः प्रदीप्तः अग्निः भाति धूमः मुनिवनं प्रविशति दूरात् परिभ्रष्टः असौ रविः अपि संक्षिप्तकुरणैः रथं व्यावर्त्य सनैः अस्तशिखरं प्रविशति,
अर्थात खगाः वासस्थानं प्रति गच्छन्ति, मुनिजनः अधुना संध्यावंदनार्थं सलिलं प्रति गच्छन्ति, नदीं प्रति गच्छन्ति, प्रदीप्तः अग्निर्भवति, ये अग्निहोत्रिणः सन्ति ते अग्निं प्रज्वाल्य तत्र तत्र कार्येषु निमज्जिताः सन्ति, पुनः धूमः सर्वत्र विराजते, दूरात् परिभ्रष्टः असौ रविरपि, असौ सूर्यः अपि बहु दूरात् भ्रमणं कृत्वा अधुना संक्षिप्त किरणैः रथं व्यावर्त्य, रथं पुनरावर्त्य शनैः शनैः अतीव शनैः शनैः अयमपि अस्तशिखरम् अस्तशिखरं प्रविशति, अस्ताचलं प्रति गच्छति। सर्वे निष्क्रान्ताः, अर्थात् अधुना काञ्चुकीयः यदा उक्तवान् पद्मावतीं यत् भवती अपि अधुना राजगृहे चलतु, उदाहरणमपि दत्तवान् यथा पक्षिणः स्वस्व वासस्थलेषु गच्छन्ति, अन्यत् सम्पूर्णं यत् सूर्यः अपि अधुना रथं व्यावर्त्य अस्ताचलं प्रति गच्छति इति। ततः अत्रैव सर्वे निष्क्रान्ताः, अत्र प्रथमाङ्कस्य समाप्तिः भवति, प्रथमोऽङ्कः अत्रैव समाप्तः स्वप्नवासव दत्तं नाटकस्य। अस्य पाठस्य उपसंहारत्वेन वक्तुं शक्नुमः यत् उक्तमस्ति आचार्य विश्वनाथेन, नाटकं ख्यातवृत्तं स्यात्, कथनस्यास्य प्रतिपदम् अनुगमनं कुर्वन्ति महाकविभासप्रणीतानि नाटकानि। अत्र अस्माभिः ध्येयं यत् इतिहासं यथा वयं जानीमः, द्वादश महाजनपदानां विषये पठितवन्तः स्मः, तर्हि ख्यातवृत्तमेव तथ्यम् आधारीकृत्य ततः एव अवन्तिका मगध पुनः वत्सराज्याणां तत्र आधारः स्वीकृत्य महाकविना भासेन नाटकस्यास्य समगुम्फनं कृतं वर्तते, तदेव ख्यातवृत्तम् अत्र वर्तते नाटकं। पुनः सर्वत्रापि अस्मिन् नाटके असमस्त सरलभाषायाः प्रयोगः दृश्यते, तदस्माभिः दृष्टं। पात्रेषु अपि पूर्णरूपेण मानवीयतत्त्वानि दृग्गोचराणि भवन्ति, ये केऽपि अत्र पात्रत्वेन भूमिकां निर्वहन्ति तेषु मानवीयत्वं वर्तते, अन्येषां संवेदनां ते स्वीकुर्वन्ति, अन्येषां वेदनां दृष्ट्वा तेषामपि संवेदना जागृता भवति, तैः सह आत्मसात्करणं तेऽपि कुर्वन्ति तेषां। पुनः अस्मिन् कालांशे रुमण्वान् नाम आमात्यस्य चरित्रवर्णनं, राज्ञः उदयनस्य विलापवर्णनं, न्यासरक्षणार्थं विनिवेद्य यौगन्धरायणस्य प्रस्थानं, तपोवनात् पद्मावत्याः प्रस्थानम् इत्येतेषां प्रसङ्गानां विषये अस्माभिः पठितम्। अत्र मनोवैज्ञानिकविवेचनमपि उच्चकोट्या विद्यते। किमस्ति, यथा सान्ध्यकालीनसमयः वर्तते, सान्ध्यकाले सर्वैरपि यत्किमपि कार्यं ये किमपि आचरन्ति तत् त्यक्त्वा स्वकीयं गृहं प्रति गन्तव्यम् इत्येव मनोवैज्ञानिकं तत्त्वम् अस्मिन् कालांशे अस्माभिः प्राप्तम्। पुनः कर्मफलश्रुतेः, कर्मफलश्रुतिः का वर्तते, यत्किमपि आदिवसम् आचरितवन्तः तस्य अधुना परिसमाप्तिः भवेत् इत्येव कर्मफलश्रुतिः अस्मिन् पाठे वर्तते, तस्य वर्णनेन कालांशस्यास्य समाप्तिः भवति। इतः अग्रे अग्रिमकालांशे पुनः वयम् अन्यद् विषयम् आधारीकृत्य पठिष्यामः, अत्रैव एतं पाठम् उपसंहरामः। अस्तु, धन्यवादः सर्वेभ्यः।